गुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ षड्विंशतितमं दशकम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैव गत्स्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः संवृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वा तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वस्मृतिव्यक्तिधन्यम्। दुग्धाम्भोदैर्मध्यभाजित्रिकूटे क्रीडन् शैले योथपोऽयं वशाभिः सर्वान् जन्तोनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं केदानप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे। हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानाम्। त्वत्सेवाया वैभवाद्दुर्निरोधं योध्यन्तं त्ववत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाघ्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं यथास्त्वम्। आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोन्वगादीत् परात्मन्। श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मात्मं भूरि कारुण्यवेगत् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात्। हस्तीन्द्रत्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यव्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ते त्वत्सारूप्यं प्राप्य देदीप्यते स्म। एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन साधं गतस्त्वं धिष्ण्यं विष्णो पाहि वातालयेश। इति श्रीमन्नारायणीये गजेन्द्रमोक्षं नाम षड्विंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।